स्वभावनां प्रस्तौमि। नमो नमः। यथैव आसं तथैव अस्मि। मम अभिव्यक्तेः विषयः भवति यथैव आसं तथैव अस्मि। अनुभवः एतादृशः विषयः तु मया स्पष्टीकृतः। यथैव आसं तथैव अस्मि। यथैव आसं तथैव अस्मि मित्र, तथैव अस्मि मित्र, तथैव अस्मि। यथैव आसं मित्र, तथैव अस्मि मित्र, तथैव अस्मि मित्र, तथैव अस्मि। बाल्यः गतः, बाल्यः गतः, बाल्यं गतं, कुमार्यमपि गतं, बाल्यं गतं, कुमार्यं गतम्। अन्यत् सर्वं गतम्, अन्यत् सर्वं गतम्। बृहत्तिः पुरिता, कार्यं पुरितं, बालः पठिता, बालः उत्तीर्णः, बालः उत्तीर्णः, बालागता। सर्वे सर्वा छात्राश्च गता। अवसर जीवनेस्मिन् अवसर नास्ति, तत्र मोह अत्रापि मोह, तत्रैव दुःखम् अत्रैव दुःखम्। सर्वत्रैव व्यस्तता प्रसरति अत्र, सर्वत्रैव व्यस्तता प्रसरति सर्वत्र। कुमार्यं गतं बाल्यं गतं, कुमार्यं गतं युवावस्था गता, युवावस्था गता, गृहस्थोऽपि गता। सेवानिवृत्तो भूत्वा किमपि किमपि करोमि नित्यं, तथैव आसं पूर्वमपि आसम्, अधुनापि अस्मि। कालः प्रचलति कदापि न अपेक्षते, कालः क्रीडति गच्छत्यायुः, कस्यापि कृते नापेक्षते आयुः, कस्यापि कृते नापेक्षते आयुः। एवमेव अनुभूयते, एवमेव अनुभूयते, तदापि आसम् अधुनापि अस्मि। सा एव शक्ति अधुनापि अस्ति, सा एव कला अद्यापि अस्ति। स तदेव पठनं, तदेव पठनम् अधुनापि अस्ति। तद्वत् लेखनम् अधुनापि अस्ति। दक्षता वर्धते
श्रुतिशक्तिः वर्धते, दक्षता वर्धते, सर्वं वर्धते, जनाः वदन्ति आयुः क्षीयते, जनाः वदन्ति आयुः क्षीयते, नास्ति चिन्ता एवमपि नानु एव एतदपि न भू एतदपि नानुभूयते एतदपि नानुभूयते कुत्र वार्धक्यं कुत्र बाल्यम् उभेपि समाने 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 ध्रुवं जनः वदन्ति भेदः भेदः जनः वदन्ति भेदः भेदः अभेदे भेद भेदे अभेद चिन्तयामि नित्यं तथैव शक्ति तथैवोत्साह प्रसरति नित्यं प्रभु कृपया करोमि नित्यं कार्यं सहर्षं त्रुटिः भवति नास्ति चिन्ता कर्म क्रियते ईश्वरमभ्यर्च्य नास्ति चिन्ता कोऽपि किं वदति अहम् अहं तु अहमुत्साहि अहमुत्साहि कर्मजीवनं कर्मणि जीवनं कर्म सत्यं कर्मणा ईश्वर प्राप्यः निश्चितं कुरु कर्म त्वं कुरु कर्म त्वं न दृष्टं मया बालाः श्वेता दर्पणे दृश्यन्ते बालाः श्वेता तदापि चिन्तयामि वृद्धो भवं न तथा न कदापि तादृशानुभवसत्यं तथैव शक्ति तथैव मति भगवन् प्रयच्छतु देहि मे नित्यं तद्वत् शक्तिं तद्वत् मतिं तद्वत् शक्तिं तद्वत् मतिं तद्वत् स्वास्थ्यं प्रयच्छतु प्रयच्छतु प्रभो प्रयच्छतु प्रभो किमपि न काम्यते किमपि न काम्यते कर्मैव जीवनं कर्मैव धर्मः कर्म ईश्वर कर्म सर्वस्वं कर्म सर्वस्वं कर्म सर्वस्वं कुरु कर्म त्वं कुरु कर्म त्वं मा चिन्तय किमपि कुरु कर्म त्वं नमो नमः।